वेलकम टू ईपीजी पाठशाला। ईपीजी पाठशालायाः कृते स्वागतं व्याहरामः। मम नाम जे रामकृष्णः इति। तिरुपतिस्थ राष्ट्रीय संस्कृत विद्यापीठस्य व्याकरण विभागे आचार्योऽस्मि। सम्प्रति महाभाष्य पत्र संबद्धतया शब्दानुशासनस्य आनुषंगिक प्रयोजनानां विषये पाठः प्रचलति। तत्र नंबर 1 पूर्वतने पाठे ते सुराः दुष्टः शब्दः यदधीतम् इत्येवं त्रयाणाम् आनुषंगिक प्रयोजनानां विषये अस्माभिः विचारः कृतः। सम्प्रति अद्यतने पाठे यस्तु प्रयुङ्क्ते अविद्वांसः विभक्तिं कुर्वन्ति इति त्रीणि आनुषंगिक प्रयोजनानि विचार्यन्ते। पूर्वं यद्यपि इदं प्रस्तुतं प्रयोजनं नाम द्विविधं भवति। यथा मुख्यं प्रयोजनम् आनुषंगिक प्रयोजनम् इति। तत्र लक्षणमुक्तमपि किं नाम मुख्य प्रयोजनत्वं किं नाम आनुषंगिक प्रयोजनत्वम् इति विषये। अन्येच्छा अनधीन इच्छा विषयत्वं मुख्य प्रयोजनत्वम् इति। यथा सुखभोगः सुखानां भोगः नाम सुखसिद्ध्यर्थं ये भोगाः अस्माभिः अनुष्ठीयन्ते सः सुखभोगः भवति मुख्यं प्रयोजनम् इति। अन्येच्छा अनधीन इच्छा विषयत्वं सुखभोगे वर्तते। अयं सुखभोगः कथमायाति इति चेत् भोजनशयनादिना एतावता भोजनशयनादिकम् अन्येच्छा अधीन इच्छा विषयत्वं तत्र वर्तते। अन्येच्छाधीन इच्छा विषयत्वं भोजनशयनादौ वर्तते इति हेतोः तस्य अर्थात् भोजनशयनादेः आनुषंगिक प्रयोजनत्वम् इति व्यवहारः। एतावता अन्येच्छा अनधीन इच्छा विषयत्वं मुख्य प्रयोजनत्वम् अन्येच्छा अधीन इच्छा विषयत्वम् आनुषंगिक प्रयोजनत्वम् इति कथितम्। व्याकरणशास्त्रे रक्षा ऊहः आगमः लाघवम् असन्देहः इति शब्दानुशासनस्य यानि प्रयोजनानि पूर्वम् अस्माभिः पठितानि तेषां प्रयोजनानां मुख्य प्रयोजनत्वेन व्यवहारः इति पूर्वमुक्तम्। एवं स्थिते आनुषंगिक प्रयोजनानि सन्ति 13। भगवता पतञ्जलिना उक्तम् इमानि च भूयः शब्दानुशासनस्य प्रयोजनानि। ते सुराः दुष्टः शब्दः यदधीतं यस्तु प्रयुङ्क्ते अविद्वांसः विभक्तिं कुर्वन्ति यो वा इमां चत्वारि उत त्वः सक्तुमिव सारस्वतीं दशम्यां पुत्रस्य एवं सुदेवो असि वरुण इत्येवं शब्दानुशासनस्य 13 आनुषंगिक प्रयोजनानि प्रोक्तानि। एतेषु 13 आनुषंगिक प्रयोजनेषु ते सुराः इति आद्यं प्रयोजनं दुष्टः शब्दः इति द्वितीयं प्रयोजनं यदधीतम् इति तृतीयं च प्रयोजनम्
आहत्य त्रीणि आनुषंगिकानि प्रयोजनानि एतावता विचारितानि। सम्प्रति यस्तु प्रयुङ्क्ते इत्यादीनाम् आनुषंगिक प्रयोजनानां विचारः अस्मिन् पाठे क्रियते। यस्तु प्रयुङ्क्ते, यस्तु प्रयुङ्क्ते कुशलो विशेषे शब्दान् यथावत् व्यवहार काले सोनन्दमाप्नोति जयं परत्र वाग्योगविदुष्यति चापशब्दैः इत्येवं यस्तु प्रयुङ्क्ते इत्याख्यं यत् आनुषंगिक प्रयोजनं तत्प्रयोजनम् इत्थं वर्णितं भगवता भाष्यकृता पतञ्जलिना। एतत् प्रयोजन संबद्धतया किंचित् वक्तव्यमस्ति। यथा एकः पूर्वपरयोः इति सूत्रे भाष्ये एकः शब्दः सम्यक् ज्ञातः सुष्ठु प्रयुक्तः शास्त्रान्वितः स्वर्गे लोके कामधुग् भवति इत्युक्तं भगवता पतञ्जलिना एकः पूर्वपरयोः सूत्रे भाष्ये। अत्र सम्यक् ज्ञातः इत्युक्ते सम्यक्त्वेन ज्ञातः अर्थात् साधुत्वेन ज्ञातः, शास्त्रान्वितः इत्युक्ते शास्त्रव्युत्पादनमार्गेण अनुसंहितः, सुप्रयुक्तः शिक्षोक्तरीत्या नाम पाणिनीय शिक्षापाठाद्युक्तरीत्या प्रयुक्तः यः शब्दः सः स्वर्गे लोके नाम इंद्रलोके कामधुग् भवति इत्युक्ते स्वाभिलषितान् पूरयति इत्यर्थः इति एकः शब्दः सम्यक् ज्ञातः इत्यादि भाष्यकाराणां वचनस्य आशयः। एवञ्च सम्यक् ज्ञातः एकोऽपि शब्दः अर्थबोधाय सुप्रयुक्तः सन् स्वर्गं नाम धर्मं प्रापयति इत्युक्ते तर्हि सर्वेषां शब्दानां ज्ञाने नाम व्याकरणशास्त्र प्रक्रिया ज्ञानपूर्वके प्रयोगे किमुत वक्तव्यं नाम कियान् वा धर्मः प्राप्नोति इति किं वा वक्तव्यम् इति। अत्र शास्त्रान्वितः इति कथनेन शास्त्रस्मरणपूर्वकं यः साधून् शब्दान् प्रयुङ्क्ते सः धर्मभाग् भवति इत्युक्तम्। एवञ्च यस्तु प्रयुङ्क्ते इति यद्वचनं वर्तते तस्यैव अनुवादकम् इदं वचनम् एकः शब्दः सम्यक् ज्ञातः इत्यादि। इदञ्च वचनं व्याकरणशास्त्राध्ययनस्य अभ्युदय हेतुत्वम् अर्थात् अदृष्टद्वारा पुरुषार्थ साधनत्वं बोधयति। यस्तु प्रयुङ्क्ते इत्यादि प्रयोजनम्। इदानीं यस्तु प्रयुङ्क्ते इति यः मन्त्रः प्रोक्तः तत्र प्रतिपदार्थः किञ्चिदिव विचार्यते। व्यवहारकाले नाम शब्दप्रयोगावसरे इत्यर्थः। व्यवहारः इत्यत्र वि अव इत्युपसर्गद्वयपूर्वकात् हृहरणे इत्यस्मात् धातोः भावे इति सूत्रेण घै प्रत्ययः क्रियते। एवं व्यवहारशब्दः निष्पन्नः। कोशे क्वचिदुक्तं यथा विनानार्थे अवसन्देहे हरणं हार उच्यते नानासन्देहहरणात् व्यवहार इति स्मृतः। अत्यन्तं स्पष्टतया व्यवहारशब्दस्य व्युत्पत्तिः अत्र प्रदर्शिता। कथं विनानार्थे नाम व्यवहारः इत्यत्र वि इति उपसर्गः यः वर्तते सः उपसर्गः वि इत्युपसर्गः नानार्थ
बोधकः नाम बहुत्वं नानात्वम् इत्यस्मिन्नर्थे विशब्दः वर्तते इति। वि अनन्तरम् अव इति वर्तते व्यवहारः इत्यत्र। अव इति शब्दस्य सन्देहः इत्यर्थः। अनन्तरं हारः इति वर्तते, हरणं हारः। एतावता किं जातं, वि अव हार एतेषां त्रयाणां मेलनेन नाना संदेह हरणम्, अतएव नाना संदेह हरणात् व्यवहार इति स्मृतः इति कोशवचनम्। क्वचिदुक्तं व्यवहारस्य महिमा कीदृशः भवति इत्युक्ते न कश्चित् कस्यचिन् मित्रं न कश्चित् कस्यचिद्रिपुः व्यवहारेण जायन्ते मित्राणि रिपवस्तथा। नाम जन्मतः न कोऽपि पुरुषः न कस्यापि मित्रं भवति। एवं जन्मतः न कोऽपि जनः अन्यस्य कस्यापि जनस्य शत्रुः अपि न भवति। अस्माकं शब्दव्यवहारः यथा भवति तं व्यवहारमाश्रित्य मित्राणि एवं शत्रवश्च भवन्ति इति शब्दव्यवहारः जीवने अत्यन्तं मुख्यः। पुनरेकवारं श्लोकं पश्यामः यथा न कश्चित् कस्यचिन् मित्रं न कश्चित् कस्यचिद्रिपुः व्यवहारेण जायन्ते मित्राणि रिपवस्तथा। अत्र कुशलः इति शब्दः अस्ति। यस्तु प्रयुङ्क्ते कुशलो विशेषेते। कुशलः इत्युक्ते प्रकृते अधीतव्याकरणः इत्यर्थः। प्रवीणे निपुणाभिज्ञ विज्ञ निष्णात शिक्षिताः विज्ञानिकः कृतमुखः कृतिकुशल इत्यपि इत्येवम् अमरकोशे कुशल शब्दस्य पर्यायाः एते उक्ताः। प्रवीणः, निपुणः, अभिज्ञः, विज्ञः, निष्णातः, शिक्षितः, विज्ञानिकः, कृतमुखः, कृती इत्येते शब्दाः कुशल शब्दस्य पर्यायाः इति। एवं स्थिते कुशल शब्दस्य व्युत्पत्तिः बहुभिः प्रकारैः प्रदर्श्यते। तद् यथा कौ अर्थात् पृथिव्याम् इत्यर्थः। गोत्रा कुः पृथिवी पृथ्वी क्ष्माव निर्वेदिनी मही इति कोशः। कुः नाम पृथ्वी इत्यर्थः। पृथिव्यां कौ नाम पृथिव्यां शलति चलति शलगतौ इति कुशलः। अथवा कौ पृथिव्यां शलयति चालयति राजकार्याणि यः सः कुशलः इति। कुः पापेशदर्थयोः इति कोशः। कु इति शब्दः पापम् इत्यर्थे इत्यस्मिन् अर्थे वर्तते इति। अतएव कुशलः इति शब्दस्य एवमपि व्युत्पत्तिः वर्तते। कोः नाम पापात् शलति बुद्धिवैभवात्। तस्य बुद्धिवैभव कारणेन यः पुरुषः पापात् चलति नाम पापात् दूरं गच्छति सः कुशलः। इत्येवं रीत्या कुशल शब्दस्य नाना प्रकारकाः व्युत्पत्तयः प्रोक्ताः। सम्प्रति अत्र यस्तु प्रयुङ्क्ते कुशलो विशेषे इत्यत्र यः कुशल शब्दः वर्तते अत्र तु अधीतव्याकरणः इत्यर्थः। अनन्तरं यस्तु प्रयुङ्क्ते कुशलो विशेषे इति वर्तते। अत्र वि इत्युपसर्गपूर्वकात् सिष धातोः घै प्रत्यये कृते विशेष इति शब्दः भवति अतिशयः इत्यर्थः। प्रकृते विशेषे नाम
यस्तु प्रयुङ्क्ते कुशलो विशेषे इत्युक्ते अर्थविशेषे इत्यर्थः। एक एव शब्दः क्वचिदर्थे केनचित् प्रवृत्तिनिमित्तेन प्रयुक्तः साधुः भवति, अन्येन प्रवृत्तिनिमित्तकेन प्रयुक्तः सः एव शब्दः असाधुर्भवति। यथा अश्वः इति वर्तते, कश्चन पुरुषः नाम अश्वः इत्यत्र तालव्यः शकारः। कश्चन पुरुषः भ्रमवशाद्वा अज्ञानवशाद्वा व्याकरणज्ञान अभावाद्वा तालव्यस्य शकारस्य स्थाने दन्त्यं सकारं प्रयुज्य अस्वः इत्येवं श्रावयति चेत् नाम वस्तुतः वक्तुः उद्दिष्टं वर्तते तुरगः तत्र प्रवृत्तिनिमित्तत्वेन आश्रितः तुरगत्वम्, अतः तालव्यशकारः प्रयोक्तव्यः। तस्मिन् अर्थे दन्त्यसकारः प्रयुज्यते चेत् अश्वः इति असाधुरेव, किन्तु स एव अश्व इति शब्दः अर्थान्तरे साधुर्भवति। यथा न विद्यते स्वं धनं यस्य सः अश्वः, तत्र सः शब्दः साधुरेव नास्ति शङ्का। अतः अर्थविशेषे नाम कस्मिन् अर्थे मया अयं शब्दः प्रयुज्यते, त्वरगः इत्यस्मिन् अर्थे प्रयुज्यते चेत् नाम प्रयोक्तुम् इष्टश्चेत् तर्हि तालव्यशकार घटिततया एव प्रयोगः कर्तव्यः, न तु दन्त्यसकार घटिततया। यद्यपि अश्वः इति शब्दः दन्त्यघटितः साधुरेव, असाधुरिति नोच्यते, किन्तु अर्थविशेषेण त्वरगः इत्यर्थः यत्र निर्दिष्टः नाम विवक्षितः तत्र तु तालव्येव शकारः। इत्येतादृशी प्रक्रियाया भवति, सैव प्रक्रिया अर्थविशेषशब्देन अत्र व्यवह्रियते। अनन्तरं यस्तु प्रयुङ्क्ते कुशलो विशेषे शब्दान् यथावत् व्यवहारकाले इति वर्तते। यथावत् नाम किम् इति चेत् अत्र किञ्चित् वक्तव्यमस्ति। केचन वर्णदोषाः उक्ताः महाभाष्ये। कथम् इत्युक्ते संवृतः, कलः, ध्मातः, एणीकृतः, अम्बूकृतः, अर्धकः, ग्रस्तः, निरस्तः, प्रगीतः, उपगीतः, क्षिण्णः, रोमशः इत्येवं 12 वर्णोच्चारणे दोषाः प्रोक्ताः। इतरेषां मते 16 दोषाः सन्ति। सम्प्रति संवृतादीनां किञ्चित् विवरणं दीयते। नाम दोषाः उक्ताः संवृतः, कलः, धमातः, तेषाम् अर्थविवरणम्। संवृतः नाम आकारादीनां विवृतानां वर्णानां संवृतत्वेन उच्चारणम् इति यद् वर्तते सः एकः दोषः। आकारः विवृतत्वेन उच्चारणीयः, सः यदि संवृतत्वेन उच्चार्यते चेत् सः एकः उच्चारणदोषः। एवं द्वितीयः कलः इति, कल विसर्गः स्थानान्तरनिष्पन्नः काकलिकत्वेन प्रसिद्धः। नाम यथा अकुह विसर्जनीयानां कण्ठः इत्येवं रीत्या तत्तद्वर्णानां स्थानानि कण्ठादीनि प्रोक्तानि। तत्र उच्चारण अज्ञानवशात् एकस्मिन् स्थाने प्रयोक्तव्ये कश्चन वर्णः तस्य पुरुषस्य तस्मिन् स्थाने न उत्पद्यते, स्थानान्तरे उत्पद्यते चेत् स एव कलह इति। स्थानान्तरनिष्पन्नः काकलिकत्वेन प्रसिद्धः, सैव काकलिकम् इत्यपि व्यवहारः। एवं ध्मातः श्वासभूयिष्ठतया ह्रस्वोऽपि दीर्घ इव लक्ष्यते। नाम एकैकस्यापि वर्णस्य
तत्र श्वासः यावान् अपेक्षितः तावानेव स्वीकर्तव्यः ततोप्यधिकतया श्वासं स्वीकृत्य इति उच्चार्यते चेत् ह्रस्वोऽपि वर्णः श्वासाधिक्यवशात् दीर्घैव श्रूयते स एव दोषः ध्मातः इति। एवम् एणीकृतः अविशिष्टः नाम किमयम् ओकारो वा औकारो वा उच्चारणे किमयम् ओकारम् उच्चारयित्वा औकारम् उच्चारयित्वा इति स्पष्टप्रतीतिः यत्र न भवति ओकारोऽपि औकारः इव उच्चार्यते कदाचित् केनचित् औकारोऽपि ओकारत्वेन उच्चार्यते चेत् तस्य एणीकृतः इति व्यवहारः। एवम् अम्बूकृतः यः व्यक्तोऽपि यद्यपि सः उच्चारितवान् स वर्णः बहिरागतः किन्तु अन्तर्मुखः इव श्रूयते चेत् तस्य अम्बूकृतः इति व्यवहारः। यथा अमरकोशे अम्बूकृतं सनिष्ठीवं तत्र तु अर्थान्तरे अमरकोशे प्रयुक्तं वर्तते भवतु। एवम् अर्धकः दीर्घोऽपि ह्रस्वयो यत्र लक्ष्यते। इतः पूर्वं ध्मातः इत्युक्ते श्वासभूयिष्ठतया ह्रस्वोऽपि दीर्घैव लक्ष्यते इत्युक्तम्। अत्र तद् विपरीतं दीर्घोऽपि यत्र ह्रस्वैव उच्चार्य श्रूयते चेत् स भवति अर्धकः इति दोषः। एवं ग्रस्तः जिह्वामूले निगृहीतः इदमेव अमरकोशे उक्तं लुप्तवर्णपदं ग्रस्तम् इति। जिह्वामूले निगृहीतः नाम जिह्वामूले गृहीतं वर्तते बहिः स्पष्टं न याति सः। एवं निरस्तः इति दोषः निष्ठुरः इत्यर्थः। निरस्तं त्वरितोदितम् इत्यमरकोशः। नवमः दोषः प्रगीतः सामवदुच्चारितः इति। नाम ह्रस्वः यथा उच्चारणीयः दीर्घः यथा उच्चारणीयः पृथः यथा उच्चारणीयः तथैव ते वर्णाः उच्चारणीयाः। ह्रस्वोऽपि नाम सामगानवत् सर्वत्रापि हा उ इत्येवं रीत्या उच्चार्यते चेत् सोऽपि कश्चन दोष एव तत्र नाम्नैव प्रतीति प्रगीतः इति। एवम् उपगीतः इत्युक्ते समीपवर्णान्तरगीत्या अनुरक्तः। क्ष्विण्णः इत्युक्ते कम्पमानः एव वर्णः उच्चारितः किन्तु वर्णे कम्पः इव भवति इति। एवं रोमश इत्युक्ते गम्भीरः। वर्णानाम् उच्चारणावसरे तावत् गाम्भीर्यं नापेक्षते किन्तु गम्भीरतया उच्चारितः रोमशः इति। एवम् अवलम्बितः इत्युक्ते वर्णान्तरसन्निभः नाम इकारोऽपि उकारवत् उच्चार्यते उकारोऽपि कदाचित् इकारोच्चार्यते तद्भवति अवलम्बितः इति। एवं निर्हतः इत्युक्ते रुक्षः इत्यर्थः। सन्दष्टः इत्युक्ते वर्धितः इव। एवं षोडशः भेदः अस्ति। विकीर्णः इत्युक्ते वर्णान्तरे प्रसृतः एकोऽपि अनेक निर्भासि। वर्णः एकैव उच्चारितः किन्तु अनेके वर्णाः उच्चारिताः इव यत्र श्रूयते तत्र विकरणः। इत्येवं रीत्या षोडश वर्णोच्चारणदोषाः सन्ति। एतादृश वर्णोच्चारणदोषरहितत्वेन प्रयोज्यते चेत् तत्र भवति यथावत् इति। एवञ्च शब्दान् यथावत् प्रयुङ्क्ते इत्यस्य एतादृश संवृतादिदोषरहिततया प्रयुङ्क्ते इत्यर्थः। इदानीं पश्यामः यस्तु प्रयुङ्क्ते कुशलो विशेषे शब्दान् यथावद् व्यवहारकाले सोनन्तमाप्नोति जयं परत्र इति। सः इत्युक्ते व्यवहारकाले तत्तदर्थविशेषे संवृतादिदोषरहिततया इतः पूर्वमुक्तया रीत्या वाचः योगः नाम प्रकृतिप्रत्ययविभागेन अर्थविशेषं परतया यः वेत्ति सः वाग्योगवित् इत्युच्यते। तादृशः शब्दान् प्रयुङ्क्ते चेत् सः ऐहिकसुखापेक्षम् ऐहिकसुखान्यपि अनुभवति। तथा तदनन्तरं शाश्वतिकं सुखम् इत्युक्ते स्वर्गो वा मोक्षे वा तदपि तदेव जयम् इत्युक्तम् उत्कर्षं नाम अतिशयितं सुखम् आप्नोति।
सोऽनन्तमाप्नोति जयं परत्र नाम इहलोके सर्वाणि सुखानि अनुभूय ततः स्वर्गादि उत्तमे लोके उत्कर्षं प्राप्नोति इत्यर्थः। स एव पुरुषः नाम व्याकरणमधीत्यापि इत्यर्थः। अपशब्दैः इत्युक्ते अपशब्द प्रयोगैः दुष्यति अपराध्यति इति श्रुत्यर्थः। अतः यः व्याकरणमधीतवान् सः अवश्यं साधून् शब्दान् प्रयुञ्जीत, अन्यथा दुष्यति अपराध्यति इत्यर्थः। अयमेव अर्थः भाष्यकृता उक्तः यथा कः इति प्रश्नः तत्र कृतः। नाम पूर्वं कथमुक्तम् इत्युक्ते वाग्योगविद्दुष्यते चापशब्दैः इत्युक्तं। तत्र प्रश्नः कृतः कः इत्युक्ते वाग्योगविदेव। कुत एतत् इत्युक्ते समाधानम् उक्तं यो हि शब्दान् जानाति अपशब्दानपि असौ जानाति यथैव हि शब्दज्ञाने धर्मः एवम् अपशब्दज्ञाने अधर्मोऽपि भवति इति। अथवा भूयानधर्मः प्राप्नोति भूयांसो अपशब्दाः अल्पीयांसः शब्दाः इति। एकैकस्य शब्दस्य बहवो अपभ्रंशाः तद्यथा गौः इत्यस्य गावी गोणी गोता गोपोतलिका इत्येवमादयः अपभ्रंशाः भवन्ति। अथ यः अवाग्योगविद् भवति अज्ञानं तस्य शरणं नाम प्रकृतिप्रत्ययविभागादि ज्ञानं यस्य नास्ति तत्र तु अज्ञानवशात् सः न हीयते इति। अत्र आक्षेपः कृतः अयं दृष्टान्तः समीचीनः नास्ति इति। कथम् इत्युक्ते विषम उपन्यासः न अत्यन्ताय अज्ञानं शरणं भवितुम् अर्हति। अयं लौकिकदृष्टान्तः अत्यन्तं रमणीयः। कथम् इत्युक्ते यो हि अजानन् वै ब्राह्मणं हन्यात् सुरां वा पिबेत् सोऽपि पतित एव स्यात् इत्युक्ते न ब्राह्मणो हन्तव्यः इति श्रुतिः। नाम ब्राह्मणहत्या न कर्तव्या इति। सः यद्यपि अयं विधिः वर्तते नाम निषेधः वर्तते न ब्राह्मणो हन्तव्यः इति, किन्तु अज्ञानवशात् कस्यचित् ब्राह्मणस्य हननं कृतं चेत् सः पापम् अनुभवति वा न वा इति प्रश्नः। एवं न सुरां पिबेत् इति श्रुतिः। नाम सुरापानं न कर्तव्यमिति। अज्ञानवशात् सुरापानं यदि कृतं स्यात् किं सः दोषाय भवति वा न वा इति पृच्छति। पश्यन्तु यो हि अजानन् वै ब्राह्मणं हन्यात् सुरां वा पिबेत् सोऽपि पतित एव स्यात् इत्युक्ते अत्र सिद्धान्तिकः उक्तम् एवं तर्हि सोऽनन्तमाप्नोति जयं परत्र वाग्योगविद्दुष्यति चापशब्दैः कः इत्युक्ते अवाग्योगविदेव। यः वाग्योगवित् विज्ञानं तस्य शरणं स तु विज्ञानेन तस्य यत् पापम् आयाति तस्य क्षालनं कर्तुं प्रभवति इति। तदनन्तरं कश्चन प्रश्नः अर्थात् काचन जिज्ञासा विहिता एतावत्पर्यन्तं भवद्भिः यस्तु प्रयुङ्क्ते कुशलो विशेषे इत्यादिकम् उक्तं कुत्र इदं पठितम् इति कोपनिरिदं पठितम् इति। नाम यस्तु प्रयुङ्क्ते इत्यादि वचनं कुत्र पठितम् इति प्रष्टुः आशयः। समाधानोक्तं भ्राजा नाम श्लोकाः इति। नाम भगवता कात्यायनेन प्रणीतानां श्लोकानां भ्राजाः इति व्यवहारः। तेषु भ्राजश्लोकेषु अयमेकः श्लोकः इति यस्तु प्रयुङ्क्ते इत्यादि। तदुपरि शङ्का कृता किञ्च भोः श्लोकाः अपि प्रमाणम्? आम् तत्र कः संशयः? श्लोकाः अपि प्रमाणत्वेन स्वीक्रियन्ते एव। किञ्चातः इति चेत् यदि प्रमाणं यदि श्लोकोऽपि प्रमाणतया स्वीक्रियते चेत् अयमपि प्रमाणं भवितुमर्हति। तर्हि मयापि एकः श्लोकः श्रुतः सोऽपि प्रमाणत्वेन स्वीक्रियेत इति। कोऽसौ श्लोकः इत्युक्ते यदुदुम्बरवर्णानां घटीनां मण्डलं महत् पीतन्नगमयेत् स्वर्गं किं तत् कर्तुगतन्नयेत् इति श्लोकः अस्ति। अयमपि श्लोकः प्रमाणभूतो वा?
अस्य श्लोकस्य अयमर्थः लोहिनीषु कलशीषु स्थितं सुराद्रव्यं पीतं यदि पीतं स्यात् तत् पानकर्तारं यदि स्वर्गं नेतुं न प्रभवति न गमयेत् तर्हि सौत्रामणियागे पात्रस्थं स्वल्पं सुराद्रव्यं कथं वा स्वर्गं नेष्यति इति। तस्य आशयः लोहिनीषु कलशीषु स्थितं सुराद्रव्यं नाम बहु भूरि तदेव स्वर्गं न गमयति चेत् सौत्रामणियागे पात्रस्थं स्वल्पं सुराद्रव्यं कथं वा स्वर्गं नेष्यति इति। अस्याः शङ्कायाः समाधानमुक्तं भोः प्रमत्तगीष एतत्र भवतः यस्तु अप्रमत्तगीतः तत्प्रमाणम्। नाम वेदविषय विप्रतिपत्त्याश्रयत्वेन अयं श्लोकः प्रमाणतया स्वीकर्तुं न योग्यः। यस्तु प्रयुङ्क्ते इत्यादि श्लोकस्तु श्रुति प्रामाण्य विषयकः। सा च श्रुतिः पूर्वोक्तया रीत्या एक शब्द सम्यक् ज्ञातः सुष्ठु प्रयुक्त स्वर्गे लोके कामधुग् भवति। अतः तां श्रुतिम् आश्रित्य इदं वचनमुक्तमिति हेतोः इदं वचनं प्रमाणं भवत्येव। अनया रीत्या शब्दानुशासनस्य आनुषङ्गिक प्रयोजनेषु चतुर्थं प्रयोजनं यस्तु प्रयुङ्क्ते इति एतावता विचारितम्। सम्प्रति पंचमम् आनुषङ्गिक प्रयोजनं यथा अविद्वांसः। अविद्वांसः प्रत्यभिवादे नाम्नो ये न पुलितं विदुः कामं तेषु तु विप्रोष्य स्त्रीष्विवायमहं वदेत् इति। अयमाशयः प्रत्यभिवादे शूद्रे इति एकं सूत्रं भगवता पाणिनिना प्रणीतम्। अशूद्र विषये प्रत्यभिवादे यद्वाक्यं तस्य टेः प्लुतः भवति इत्यत् सूत्रार्थः। टी नाम किम्? अचोऽन्त्यादि टी। अचामध्येयो अन्त्यः सहादिः यस्य तट्टि संज्ञं स्यात्। नाम प्रत्यभिवादे अर्थे प्लुतः उक्तः। प्रत्यभिवादो नाम इत्युक्ते अभिवादन अनन्तरं प्रयुज्यमानम् आशीर्वचनात्मकं वाक्यं प्रत्यभिवादः इति अभिधीयते। उदाहरणार्थं कश्चन देवदत्तः इति सः अन्यस्य कस्यचन महानुभावस्य सकाशे महापुरुषस्य सकाशे आगत्य अभिवादये देवदत्तोऽहम् इति वदति। अहं देवदत्तः अस्मि अभिवादये इति। तदानीं प्रत्यभिवादने इदं वाक्यं प्रयोक्तव्यं यथा आयुष्मान् भव देवदत्ता। प्लुतः तत्र कर्तव्यः प्रत्यभिवादे शूद्रे इति। अस्मिन् सूत्रे एकं वार्तिकं पठितं यथा स्त्रियाम्न। नाम स्त्रीणां विषये तु प्लुतः न कर्तव्यः इति। यथा अभिवादये गार्ग्यहं। गार्गी नाम्नी काचन स्त्री आगत्य कंचन पुरुषम् अभिवादयते। एवं रीत्या सा वदति अभिवादये गार्ग्यहं। तदानीं प्रत्यभिवादवाक्ये आयुष्मती भव गार्गी तावदेव वक्तव्यं, तत्र प्लुतः न उच्चारणीयः। एतद्वार्तिकलब्धार्थ एव नाम स्त्रियाम्न इति वार्तिकेन यो अर्थो लभ्यते स एव अर्थः अत्र अविद्वांसः इत्यादिना प्रतिपाद्यते। अविद्वांसः इत्युक्ते न विद्वांसः अविद्वांसः अवैयाकरणाः इत्यर्थः। अत्र विद्वस् शब्देन व्याकरणविदुषः एव ग्रहणम्। अतः व्याकरणशास्त्रं ये न जानन्ति न विदन्ति ते प्रत्यभिवादे प्रत्यभिवादन वेलायां प्रत्यभिवादे शूद्रेति सूत्रानुसारेण प्लुतमुच्चारयितुं न जानन्ति। के न जानन्ति? ये व्याकरणशास्त्रं न विदन्ति ते। अतः
तेषां सकाशे नाम तादृशानाम् अवैयाकरणानां सकाशे नाम गोत्रादिकम् अनुक्त्वा अयमहं नमामि तावदेव प्रयोक्तव्यम् इत्याशयः। अतः प्रामाणिकः अभिवादयिता इत्युक्ते अभिवादनशीलः यः भवति सः चिन्तयति तत्र कश्चन वैयाकरणः अस्ति तस्य सकाशे गत्वा अभिवादः क्रियते चेत् आशीर्वचनवेलायां किमपि विशिष्टं वाक्यं सः प्रयुङ्क्ते तत्तु अत्यन्तं शोभते इति विचिन्त्य सः तादृशस्य वैयाकरणस्य सकाशे एव गत्वा ततः प्रत्यभिवादनम् अभिलषति। अतः यस्तु व्याकरणशास्त्रप्रक्रियां जानाति स एव प्रत्यभिवादनवेलायां प्लुतमुच्चारयितुं प्रभवति। अतः तस्य पुरुषस्य सकाशे नाम गोत्रोच्चारणपूर्वकं मया अभिवादनं कर्तुं शक्यते। स एव वैयाकरणः आयुष्मान् भवदेव दत्ता इत्येवं रीत्या प्लुतं कर्तुं प्रभवति इति सः निश्चिनोति। अतः प्रत्यभिवादे प्लुतोच्चारणयोग्यता सिद्ध्यर्थं व्याकरणशास्त्रम् अध्येतव्यमेव। अत एव उक्तं स्त्रीवन्मा भूमा इत्यध्येयं व्याकरणम् इति। यथा स्त्रीषु गोत्रोच्चारणपूर्वकम् अभिवादनं न क्रियते पूर्वोक्तया रीत्या, किन्तु अयमहं नमामि इत्युक्त्वा अभिनयमात्रं क्रियते, तथा अविद्वत्सु व्यवहर्तव्यम्। अविद्वत्सु इत्युक्ते ये प्लुतप्रक्रियां न जानन्ति तत्र केवलम् अयमहं नमामि तावदेव वक्तव्यं, नामगोत्रोच्चारणपूर्वकम् अभिवादनं न कर्तव्यम् इति। एवं रीत्या करणेन तद्वत् करणेन इत्युक्ते केवलं नाम अभिवादये अहं तावदेव इति कथनेन सूचितशास्त्र अज्ञानित्वकृत अपमानप्रयुक्तदुःखभाजः वयं मा भूम। सः मत्सकाशे अभिवादनं न करोति, कुतः? अहं प्लुतं न जानामि इति हेतोः। इत्येवं किञ्चित् अपमानम् अनुभवति प्रत्यभिवादयेत। अतः तादृशस्य अज्ञानित्वकृत अपमानप्रयुक्तदुःखनिवृत्तये व्याकरणशास्त्रमध्येतव्यम् इति। अत्र प्रश्नः, भोः कश्चन श्लोकः अस्ति, यथा मनुस्मृतौ आयुष्मान् भव सौम्येति वाच्यो विप्रोऽभिवादने अकारश्चास्य नाम्नोऽन्ते वाच्यः पूर्वाक्षरः प्लुतः इति। नाम पूर्वोक्ते अर्थः, यस्तु कस्यचन सकाशे आगत्य अभिवादनं करोति चेत् प्लुतोच्चारण आयुष्मान् भव सौम्येति वाच्यो विप्रो अभिवादने अकारस्यास्य नाम्नोऽन्ते वाच्यः पूर्वाक्षरः प्लुतः। नाम टेः प्लुतः कर्तव्यः इति मनुस्मृत्या एव इदं ज्ञायते किल। एतदर्थं व्याकरणशास्त्राध्ययनस्य का आवश्यकता इति प्रश्नः। अत्र उत्तरं, तत्र यद्यपि पूर्वाक्षरः प्लुतः वक्तव्यः इति वर्तते। प्लुतो नाम किम् इत्युक्ते पुनः ऊकालो झ्रस्वदीर्घप्लुतः इति सूत्रार्थः तेन अवश्यं ज्ञातव्यः। नाम एकमात्रो भवेद्ह्रस्वः, द्विमात्रो दीर्घ उच्यते, त्रिमात्रस्तु प्लुतो ज्ञेयः, व्यञ्जनं त्वर्धमात्रकम्। ऊकालो ह्रस्वदीर्घप्लुतः। एकमात्राकालिकः वर्णः ह्रस्वः, द्विमात्राकालिकः अच् दीर्घः, त्रिमात्राकालिकः अच् प्लुतः। इत्येवं रीत्या
अयं वर्णः ह्रस्वः अयं दीर्घः अयं प्लुतः इति तस्य ज्ञानं कदा भवति? व्याकरणशास्त्राध्ययनेनैव इति हेतोः मनुस्मृतिवचनं यद्यपि वर्तते किन्तु प्लुतः कर्तव्यः इति मनुना उक्तं, किन्तु सः प्लुतो नाम कः इत्युक्ते एतदर्थम् अवश्यं व्याकरणशास्त्रम् अध्येतव्यमेव इति। अनया रीत्या अविद्वांसः इत्याख्यं पंचमम् आनुषङ्गिकप्रयोजनम् एतावता विचारितम्। सम्प्रति शब्दानुशासनस्य आनुषङ्गिकप्रयोजनेषु षष्ठं प्रयोजनं वर्तते विभक्तिं कुर्वन्ति इति। अत्रादौ विभक्तिशब्दवाच्यः कः इति प्रश्नः। नाम व्याकरणशास्त्ररीत्या प्रकृतिः द्विविधा भवति। धातुरूपा प्रकृतिः एवं प्रातिपदिकरूपा प्रकृतिः इति। तत्र धातुरूपा या प्रकृतिः ततः वर्तमाने रट् इत्यादिभिः सूत्रैः ये लकाराः विहिताः तेषां लकाराणां स्थाने तिप् तस् झिस् इप् थस्थमिवस्मस्ताताञ्झथासाथां द्वमिड्वहिमैं इत्येवं अष्टादश आदेशाः उक्ताः तत्तल्लकाराणां स्थाने। तिबादयः इत्युच्यते, किञ्चित् पार्श्वे स्थापयामः। एवं प्रातिपदिकरूपा या प्रकृतिर्वर्तते, राम इत्यादि प्रातिपदिकरूपया प्रकृतिः, तत्र सोजसमोक्षस्टाभ्यां भिस्ङेभ्यां भिस्ङसिभ्यां भिस्ङसोसां ङोस्सुप् इति सूत्रेण सु औजस् इत्येवमादयः एकविंशतिः प्रत्ययाः उक्ताः प्रातिपदिकात्। अनया रीत्या प्रातिपदिकाद्विहिताः ये स्वादयः एकविंशतिः प्रत्ययाः, धातोः विहिताः ये अष्टादश तिङ् प्रत्ययाः, एतेषाम् उभयेषां विभक्तिसंज्ञा विभक्तिश्च सुप्तिङौ विभक्तिसंज्ञौ स्तः इत्येवम् एतेषां विभक्तिसंज्ञा उक्ता। अत्र विभक्तिं कुर्वन्ति इति वर्तते। कुर्वन्ति इत्युक्ते करोति कुरुतः कुर्वन्ति इतिवत् नायं लडन्तः प्रयोगः, किन्तु लिङर्थे लेट् इति सूत्रानुसारेण लेट् लकारः अत्र प्रयुक्तः। विभक्तिं कुर्वन्ति इत्युक्ते विभक्तिं कुर्युः इत्यर्थः। कथं विभक्तिं कुर्युः इत्युक्ते भगवता भाष्यकृता प्रोक्तं याज्ञिकाः पठन्ति प्रयाजाः सविभक्तिकाः कार्याः इति। याज्ञिकाः इत्युक्ते यज्ञकाण्डभवाः शब्दाः। नाम यज्ञ इत्यस्मात् प्रातिपदिकात् अध्यात्मादेष्ठैष्यते इति वार्तिकेन ठै प्रत्यये आदिवृद्धौ ठकारस्य स्थाने इकादेशे च याज्ञिकः शब्दः सिद्ध्यति। याज्ञिकाः नाम यज्ञकाण्डे भवाः शब्दाः इति। इदानीं प्रश्नः आयाति, याज्ञिकाः पठन्ति नाम शब्दानां पठनकर्तृत्वं कथम्? पठनकर्तृत्वं कस्यचन पुरुषस्य भवितुमर्हति, शब्दानां पठनकर्तृत्वं कथम् इति चेत् तत्र इदं समाधानं शब्दानामपि क्वचित् पठनकर्तृत्वम् अस्त्येव इति। यथा ऋषिः पठति इति प्रयोगः। ऋषिः नाम वेदः इत्यर्थः। वेदः पठति इति कथं? वेदः न पठति, कश्चन वेदवित् वेदं पठति। वेदः कथं पठति इत्युक्ते शब्दात्मकस्य वेदस्यापि पठने कर्तृत्वम् अङ्गीकृतम्। एवमेव शृणोत ग्रावाणः, हे ग्रावाणः शृणोत। ग्रावन् शब्दस्य अर्थः भवति पाषाणः इति अर्थः, अथवा पर्वतः इति वा अर्थः। अतः अचेतनं पर्वतं वा अचेतनान् पर्वतान् वा
अचेतनान् पाषाणान् वा उद्दिश्य शृणोत इति कथं वक्तुं शक्यते इति चेत् अचेतनेऽपि चेतनत्वं स्वीक्रियते इत्यर्थः। याज्ञिकाः इत्युक्ते यज्ञकाण्डे भवाः शब्दाः तत्रापि इदमुक्तं ऋषिः पठति शृणोत ग्रावाणः इति तद्वत् प्रकृतेऽपि। एवञ्च याज्ञिकाः इत्युक्ते यज्ञकाण्डभवाः वैदिकाः शब्दाः पठन्ति इत्युक्ते उपदिशन्ति इत्यर्थः। वेदः न पठति, वेदः उपदिश्यति। कथम् इति चेत् अत्र इदानीं किञ्चित् वैदिकी प्रक्रिया अस्माभिः विचारणीय। दर्शपूर्णमासाभ्यां जुहोति इत्येकं वाक्यं, विधिवाक्यमिदम्। अत्र दर्शपूर्णमासाङ्गत्वेन प्रयाजयागाः केचन विहिताः। प्रयाजाः इत्युक्ते प्रधानयागात् प्राक्, प्रधानः यः यागः तस्मात् प्राक् युज्यन्ते इति प्रयाजाः। प्र इत्युपसर्गपूर्वक यज देवपूजा संगतिकरणदानेषु इत्यस्मात् धातोः घै प्रत्यये अदुपधाय इति सूत्रेण उपधा दीर्घे च प्रयाजाः इति सिद्ध्यति। एवं स्थिते दर्शपूर्णमासे इतः पूर्वमुक्तं दर्शपूर्णमासाभ्यां जुहोति इति, तत्र पञ्चप्रयाजाः विहिताः। ते च भवन्ति यथा समिधो यजति, तनूनपातं यजति, इडो यजति, बर्हिरी यजति, स्वाहाकारं यजति इति। अत्र आधानोत्तरं यदि यजमानः उदरव्यथावान् स्यात्, उदरे व्यथा भवति चेत्, अथवा संवत्सर मध्ये तस्य महती विपत्तिः काचन आयाति चेत् तदानीं नैमित्तिकीं पुनराधानेष्टिं विधाय तत्र इदमाम्नातं किमिति प्रयाजाः सविभक्तिकाः कार्याः, तस्मिन् समये प्रयाजाः सविभक्तिकाः कार्याः इति। अत्र पूर्वमुक्तं विभक्ति इत्युक्ते सुपां तिङाञ्च विभक्ति संज्ञा इति। न केवला प्रकृतिः प्रयोक्तव्या नापि केवलः प्रत्ययः इति नियमः वर्तते। अयं नियमः किं सूचयति इत्युक्ते शुद्धा प्रकृतिः, शुद्धः नाम केवला प्रकृतिः, केवलः प्रत्ययो वा न प्रयोक्तव्यः, किन्तु प्रकृतिसहितः प्रत्ययः अथवा प्रत्ययसहितः प्रकृतिः प्रयोक्तव्या इति। सा च प्रकृतिः अत्र भवति अग्निः इति। अतएव निरुक्ते देवताकाण्डे अथ किं देवताः प्रयाजानुयाजाः, नाम प्रयाजयागेषु अथवा अनुयाजयागेषु देवताः किं देवताः इति प्रश्ने आग्नेया इति तु स्थितिः इति निरुक्ते समाहितम्। अत्र प्रयाजाः इत्युक्ते प्रयाज यागसम्बद्धाः मन्त्राः इत्यर्थः। तथा च पूर्वोक्ताः पञ्चप्रयाजमन्त्राः ये सन्ति, यथा समिधो यजति, तनूनपातं यजति, इडो यजति, बर्हिर्यजति, स्वाहाकारं यजति इत्यत्र एतेषु पञ्चसु आदितः ये चत्वारः सन्ति, नाम समिधो यजति, तनूनपातं यजति, इडो यजति, बर्हिर्यजति, नाम स्वाहाकारं यजति इत्येकं विहाय तत्र चतस्रः विभक्तयः अग्निशब्दप्रकृतिकाः पठ्यन्ते इति श्रौतग्रन्थेषु द्रष्टव्यम् इति शब्दकौस्तुभे दीक्षितमहाशयैः इदमुक्तम्। ते च मन्त्राः सन्ति, नाम चतुर्षु प्रयाजेषु मन्त्राः सन्ति, यथा ये यजामहे भूर्भुवस्वः समिधो अग्ने अग्ने आज्यस्यव्येतु वौषट् इति आद्यः मन्त्रः। द्वितीयः ये यजामहे भूर्भुवस्वः तनूनपात् अग्नावग्ने आज्यस्य व्येतु वौषट्
तृतीयः मन्त्रः ये यजामहे भूर्भुवस्सुवरिडो अग्निना अग्ने आज्यस्य व्येतु। चतुर्थः ये यजामहे भूर्भुवस्वरः बहिरग्निमग्ने आज्यस्य व्येतु वौषट् इति। अत्र एतेषु चतुर्षु मंत्रेषु संबुद्धि सप्तम एकवचन तृतीय एकवचन द्वितीय एकवचन रूपाः अग्निशब्द प्रकृति विशिष्टाः विभक्तयः प्रयोक्तव्याः। इत्युक्ते संबुद्धौ हे अग्ने, सप्तम एकवचने अग्नौ, तृतीय एकवचने अग्निना, द्वितीय एकवचने अग्निम् इत्येवं रीत्या। इत्थम् अत्र सविभक्तिकत्वेन प्रयाजमन्त्राणां प्रयोगाय व्याकरणशास्त्रम् अवश्यम् अध्येतव्यम्। अनेनैव आशयेन भगवता भाष्यकृता प्रोक्तं यथा न चान्तरेण व्याकरणं प्रयाजाः सविभक्तिकाः शक्याः कर्तुम् इति। अंतरेण व्याकरणम् इत्युक्ते व्याकरणशास्त्रं विना इत्यर्थः। अत्र अंतरान्तरेण युक्ते इति सूत्रेण व्याकरणशब्दात् द्वितीया विभक्तिः भवति। एवं न चान्तरेण व्याकरणं प्रयाजाः इत्युक्ते पूर्वमुक्तया रीत्या प्रयाजयागपठिताः मन्त्राः सविभक्तिकाः इत्युक्ते विभक्तिसहिताः न शक्याः प्रयोक्तुं न शक्यन्ते। कदा न शक्यन्ते? व्याकरणं विना न शक्यन्ते। अतः अवश्यं व्याकरणशास्त्रम् अध्येतव्यमेव इति विभक्तिं कुर्वन्ति इति इदम् आनुषङ्गिकं प्रयोजनं व्याकरणशास्त्राध्ययनस्य आवश्यकतां सूचयति। अनया रीत्या अस्मिन् पाठे यस्तु प्रयुङ्क्ते अविद्वांसः विभक्तिं कुर्वन्ति इत्येवं त्रयाणां शब्दानुशासनस्य आनुषङ्गिकप्रयोजनानां विषये एतावता विचारः कृतः इति शम्।